भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। माण्डुक्योपनिषदि चतुर्थो मंत्रः। स्वप्नस्थानो अन्तःप्रज्ञः सप्तांग एकोनविंशतिमुखः प्रविविक्तभुक् तैजसो द्वितीयः पादः। अयं चतुर्थो मंत्रः। इतः पूर्वं जागरितस्थानो बहिष्प्रज्ञः सप्तांग एकोनविंशतिमुखः स्थूलभग्वैश्वानरः प्रथमः पादः इत्यस्मिन् मंत्रे आत्मनः जागृतावस्थायाः वर्णनं विहितम्। इदानीं तस्यैव आत्मनः स्वप्नावस्थाविवरणम् अस्मिन् मन्त्रे क्रियते। स्वप्नस्थानो अन्तःप्रज्ञः। स्वप्नः स्थानम् अस्य तैजसस्य इति स्वप्नस्थानम्। स्वप्नस्थानः स्वप्नः इति या स्वप्नावस्था अर्थात् स्वप्नकालिकी अवस्था या भवति सा एव अवस्था यस्य स्थानं भवति सः स्वप्नस्थानः अर्थात् तैजसः। तैजसस्य इदं विशेषणं सः तैजसस्य स्वप्नस्थानः। जाग्रत् प्रज्ञा अनेक साधना बहिर्विषयेव अवभासमाना मनस्पन्दनमात्रा सती तथाभूतं संस्कारं मनसि आधत्ते। इदानीं जाग्रत् प्रज्ञा इत्युक्तौ जाग्रत् काले जाग्रन्नाम बहिरिन्द्रियाणां व्यापारवती अवस्था। यस्याम् अवस्थायां बहिरिन्द्रियाणि सर्वाण्यपि कार्यं कुर्वन्ति सा जाग्रदवस्था। तस्यां जाग्रदवस्थायाम् अनेक साधनोपेतत्वेन ये विषयाः अनुभूयन्ते यादृश प्रज्ञाञ्च जनयन्ति तादृश प्रज्ञा अर्थात ज्ञानं यद्भवति तज्ज्ञानं सर्वमपि मनसि संस्कारात्मना तिष्ठन्ति। अनुभवात् परं संस्काररूपेण तिष्ठन्ति। तदेव विव्रियते अत्र जाग्रत् प्रज्ञा अनेक साधना। अनेक साधना नाम अनेकानि साधनानि यस्याः सा अथवा यस्यां सा अनेक साधना जाग्रत् प्रज्ञा इत्यस्य विशेषण। बहिर्विषय इव अवभासमान बहिर्विषयरूपेण जागृति अनुभवः भवति। बहिः विद्यमानानां विषयाणाम् इन्द्रियसम्बन्धेन तावत् यादृशं ज्ञानं जायते तादृशज्ञानं सर्वमपि मनसि संस्काररूपेण अवतिष्ठते। अतएव उच्यते बहिर्विषयेव अवभासमाना। जाग्रति बहिर्विषयत्वम् अस्ति परन्तु स्वप्नकाले बहिः विषयाः तत्र न भवन्ति। विषयाभावे अपि बहिः विषयाः सन्ति इव भासन्ते। कदा? स्वप्ने। अतः बहिर्विषयेव अवभासमाना परन्तु मनस्पन्दनमात्रा। तत्सर्वम् अपि मनसः स्पन्दनमात्रम् अर्थात् मनोव्यापारमात्रं सति तथाभूतं संस्कारं मनसि आधत्ते। तादृशरूपेणैव संस्कारः मनसि जायते। जाग्रत्काले यद्यदनुभूयते तत्सर्वमपि तद्रूपेणैव संस्कारं जनयति। जाग्रत्काले बहिर्विषयाः सन्ति। तादृशबहिर्विषयविषयक ज्ञानं जायमानं तादृशमेव संस्कारं मनसि आधत्ते। तन्मनः तादृशं मनः कीदृशं
जाग्रद्वासना वासितं मनः तथा संस्कृतं चित्रित इव पटः। तथा संस्कृतं नाम जाग्रत्काले यादृश अनुभवः भवति तादृश अनुभवाहित संस्कारः, तादृश संस्कारेण संस्कृतं भवति मनः, अर्थात संस्कारयुक्तं भवति संस्कृतं। चित्रित इव पटः, यथा पटे शुभ्रपटे चित्रं लिखितं चेत् यथा चित्रितं भवति तद्वस्त्रम् अथवा पटः बाह्यसाधन अनपेक्षम् अविद्याकामकं कर्मभिः। इदानीं बाह्यसाधनानाम् अपेक्षा नास्ति। बाह्यसाधनानि तावत् जाग्रति साधनानि भवन्ति, इन्द्रियादीनि। तानि साधनानि इदानीं न सन्ति, इन्द्रियादीनि न सन्ति स्वप्नकाले। इन्द्रियाणां सर्वेषाम् उपरमात् तादृशबाह्यसाधनं विनैव अविद्याकामकर्मभिः प्रेर्यमाणं जाग्रत्वत् अवभासते। परन्तु जाग्रति यानि बाह्यसाधनानि भवन्ति स्वप्ने तानि बाह्यसाधनानि न भवन्ति। अथापि तर्हि तादृशदर्शने किं साधनं, किमपि साधनं स्यात् किल इत्युक्तौ अविद्याकामकर्मभिः प्रेर्यमाणम् इदं मनः अविद्यया कामेन कर्मणा च प्रेर्यते। अविद्यया प्रेर्यते, कामेन प्रेर्यते, कर्मणा च प्रेर्यते। तादृश प्रेरणा विशिष्टं सन् मनः जाग्रद्वत् प्रज्ञां जनयति। जाग्रद्वत् इत्युक्तौ वत् शब्दः जाग्रत् इव, यथा जाग्रत् तथा स्वप्नः, अर्थात् बहिर्विषयज्ञानमिव जनयति ज्ञानं। तथा चोक्तम् अस्य लोकस्य सर्वावतो मात्राम् अपादाय इति। अस्य लोकस्य सर्वावतः मात्राम् अपादाय एतादृशरूपेण तत्र बृहदारण्यकश्रुतिः एवं भवति। अस्य लोकस्य अर्थात् जागरितलोकस्य तस्य विशेषणं सर्वावदिति। सर्वा साधनसम्पत्तिः अस्मिन्निति सर्ववान्, सर्ववानेव सर्वावान्। तस्य मात्रा लेशतः वासना ताम् अपादाय अपच्छिद्य गृहीत्वा स्वपिति। कदा? स्वप्ने। अर्थात् जाग्रत्कालीन वासनाम् आदाय स्वपिति स्वप्ने सर्वावतः मात्रामपादाय। तथा परे देवे मनसि एकी भवति इति प्रस्तुत्य अन्यत्र च परे देवे मनसि एकी भवति। तत्र परत्वं मनसः असाधारणकारणत्वात् परत्वम्। एतादृश स्वप्नस्य प्रधानं कारणम् असाधारणकारणम् इत्युक्तौ मनः एव। तदैव मनसः परत्वम् अथवा तदुपाधित्वाद्वा। देवत्वं देवे इत्युक्तौ अस्य देवत्वं कथं? द्योतनात् प्रकाशात्मकत्वात्, मनसः तैजसत्वात् प्रकाशात्मकत्वम् अभिधीयते। अतः तन्मनः ज्योतिः, ज्योतिश्शब्दात् तस्मिन् एकी भवति। स्वप्ने द्रष्टा मनःप्रधानो भवति इत्यर्थः। स्वप्ने द्रष्टा मनःप्रधानः। मनः एकमस्ति चेदेव स्वप्नः भवति, मनः नास्ति चेत् स्वप्नः न भवति। इतराणि इन्द्रियाणि न भवन्ति, अन्यत् किमपि न भवति, बाह्यसाधनानि किमपि न भवन्ति। इन्द्रियाणि बहिरिन्द्रियाणि सर्वाण्यपि लीनानि भवन्ति, किमपि नास्ति। मनः एकमेव जाग्रति तदानीम्। अतः मनस्साधनमात्रः मनसि एकी भवति, तत्प्रधानो भवति। अतः स्वप्ने स्वप्रकाशः द्रष्टा मनसः साहाय्येन अत्रैष देवः स्वप्ने महिमानम् अनुभवति इत्येवम्
आथर्वणे तदेव व्यपदिश्यते। अत्रैष देवः स्वप्ने महिमानम् अयं तावत् देवः अर्थात मनः एव देवः महिमानम् अनुभवति। अर्थात इंद्रियापेक्षया अंतस्थत्वान् मनसः तद्वासनारूपा च स्वप्ने प्रज्ञा यस्या। इंद्रियापेक्षया मनः अंतस्थं मनः भवति। इंद्रियाणि बाह्यसाधनानि बहिर्वर्तन्ते, मनः अन्तः वर्तते इति कृत्वा अंतस्थत्वा अन्तः विद्यमानत्वात् तत्र अंतस्थत्वान् मनसः तद्वासनारूपा च स्वप्ने प्रज्ञा। स्वप्ने जायमाना प्रज्ञा किं रूपा इत्युक्तौ मनसि विद्यमान वासना रूपा। मनोवासना एव अंतःप्रज्ञरूपेण भासते। तद्यस्य सः अंतःप्रज्ञः जीवस्य। विषयशून्यायां प्रज्ञायां केवलप्रकाशस्वरूपायां विषयत्वेन भवति इति तैजसः। वस्तुतः इयं प्रज्ञा अंतःप्रज्ञा नाम मनः एव। तादृश अंतःप्रज्ञरूपे मनसि अथवा मनःप्रधानः यः जीवो भवति केवलप्रकाशस्वरूपायां, केवलप्रकाशरूपेण मनः वर्तते। मनः एव तत्र प्रकाशरूपेण विषयरूपेणापि भवति। तद्विशिष्टः विषयी जीवः, विषयी विषयित्वेन भवति इति तैजसः एतादृशरूपः। एवञ्च अत्र किमुक्तं, तैजसस्वरूपम् उक्तं। तैजसः नाम प्रथमः तावत् पादः वैश्वानरः प्रथमः पादः, द्वितीयः पादः तैजसः पादः इत्युक्तौ जीवस्यैव नामभेदः। प्रथमतः जीवस्य जाग्रत्काले वैश्वानर इति नाम, स्वप्नकाले तस्यैव तैजस इति नाम। कुतः तैजसः इत्युक्तौ तेजःप्रधान मनोरूप उपाधिमत्वात्। मनोरूप उपाधिं स्वीकृत्यैव तत्र अन्ये विषयाः न भवन्ति। मनोतिरिक्तविषयाः दृश्यप्रपञ्चो वा नास्ति। केवलं जाग्रद्वासनावासितम् अन्तःकरणमात्रं तिष्ठति। तादृशमनोरूप उपाधिमान् जीवः मनोगतवासनाभिः जाग्रत्वत् स्वप्नं पश्यति। विश्वस्य सविषयत्वेन प्रज्ञायाः स्थूलायाः भोज्यत्वं। विश्वः तावत् अर्थात् वैश्वानरः इति जाग्रत्काले प्रथमपादे विवरणं दत्तं किल, तस्य तावत् सविषयत्वं। विषयाः सन्ति तत्र। जाग्रत्काले बाह्यविषयाः सन्ति, स्वप्नकाले बाह्यविषयाः न सम्भवन्ति। अत एव सः स्थूलभुग् भवति। स्थूलाः विषयाः तत्र सन्ति। इह पुनः केवला वासनामात्र, अत्र विषयाः न भवन्ति, विषयाणां वासनामात्रमस्ति। वासनामात्रयुक्तं मनः यद्वर्तते तद्विशिष्टश्चेतनः जीवः। अतः केवला वासनामात्रा प्रज्ञा भोज्या इति प्रविविक्तो भोगः। तत्र स्थूलभग्वैश्वानरः जागृतवस्थायां तदपेक्षया पृथक् अत्र वासनामात्रविषयभोगः अस्य वर्तते। विषयाः स्थूलाः अत्र न सन्ति। घटपटादिः विषयाः जाग्रद्वत् स्वप्ने न भवन्ति, केवलं वासनामात्ररूपेण। अतः तदपेक्षया प्रविविक्तो भोगः समानमन्यत् इति द्वितीयः पादः तैजसः। अनन्तरं तृतीयः अर्थात् अवस्थारहितस्य आत्मनः अवस्थावत्वमेव। अत्र तिस्रः अवस्थाः जाग्रत् स्वप्न सुषुप्तिः इति अवस्थात्रयं विवरीतुं प्रथम वैश्वानर इति जागृदवस्थायाः वर्णनं, तैजस इति स्वप्नावस्थायाः वर्णनं विहितम्। इह पुनः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत् सुषुप्तं। सुषुप्तस्थान एकीभूतः प्रज्ञानघन एव आनन्दमयो ह्यानन्दभुक् चेतोमुखः प्राज्ञस्तृतीयः पादः। तदनन्तरमुच्यते दर्शनादर्शनवृत्त्योः तत्त्वाप्रबोधलक्षणस्य स्वापस्य तुल्यत्वात् सुषुप्तिग्रहणार्थं यत्र सुप्तः इत्यादि विशेषणम्।
यत्र सुप्तो न कंचन कामं कामयते न कंचन स्वप्नं पश्यति। जाग्रत काले कामं कामयते, स्वप्न काले स्वप्नं पश्यति, परंतु यत्र सुप्तः, यदा सुप्तः काममपि न कामयते स्वप्नमपि न पश्यति, केवल निद्रायुक्तः तत् सुषुप्तम्। तदेव उच्यते दर्शन अदर्शन वृत्त्योः तत्व अप्रबोध लक्षणस्य स्वापस्य तुल्यत्वा। स्वापः सुषुप्तौ यथा भवति, स्वापो नाम किं? स्वापः इत्युक्तौ तत्व अप्रबोधः स्वापः। किमपि तत्त्वं न जानाति चेत् सः स्वापः। तत्त्वं तावत् जाग्रत्यपि न जानाति, स्वप्नेपि न जानाति, तर्हि सुषुप्त्यपेक्षया जाग्रत् स्वप्नयोः कथं विशेषः, को भेदः? तत्त्व अप्रबोधः इति तु तिसृष्वपि अवस्थासु समानं। तर्हि यदा तिसृष्वपि अवस्थासु सामान्यमिदं स्वापावस्थायाः पृथक्करणं कथम् इत्युक्तौ तदर्थमेव एवमुच्यते यत्र सुप्तो न कंचन कामं कामयते। कामं यत्र न कामयते तत् सुषुप्तम्। एवञ्च जागृतावस्थायाः अपेक्षया सुषुप्त्यवस्थायाः पृथक्करणं। न कंचन स्वप्नं पश्यति यत्र इति कथनेन स्वप्नापेक्षया इदं भिन्नम् इति सुषुप्त्यवस्थायाः पृथक्करणार्थमेव इदं विशेषणम्। अथवा प्रकारान्तरेण त्रिष्वपि स्थानेषु तत्त्वाप्रतिबोधलक्षणस्वापो अविशिष्ट इति पूर्वाभ्यां सुषुप्तं विभज्यते। तत्र दर्शन अदर्शन वृत्त्योः पूर्वम् उक्तम्। इदानीं तिसृष्वपि अवस्थासु अथवा त्रिष्वपि स्थानेषु तत्त्व अप्रतिबोधो लक्षणस्वापः। तत्त्वं तावत् परमात्मतत्त्वमेव तत्त्वं। तत्तु जागृतावस्थायामपि न जानाति, स्वप्नावस्थायामपि न जानाति, सुषुप्त्यवस्थायामपि न जानाति। अतः तादृशस्वापः अविशिष्टः इति कृत्वा पूर्वाभ्यां सुषुप्तं विभजते। यत्र सुप्तो न कंचन कामं कामयते इति एकेन, न कंचन स्वप्नं पश्यति इति पूर्व अवस्थाद्वयं पृथक् कृत्य सुषुप्तिः विव्रियते। यत्र यस्मिन् स्थाने काले वा सुप्तः न कंचन कामं कामयते, काममपि न कामयते, न कंचन स्वप्नं पश्यति, कमपि स्वप्नं न पश्यति। न हि सुषुप्ते पूर्वयोरिव अन्यथा ग्रहणलक्षणं स्वप्नदर्शनं कामो वा कश्चन विद्यते। तत्र जागृतावस्थायाम् अन्यथा विद्यते, अन्यथा गृह्णाति। रज्जुं सर्पत्वेन पश्यति, शुक्तिं रजतत्वेन वा पश्यति, तदेव अन्यथा ग्रहणं। परन्तु अन्यथा ग्रहणमस्ति तत्र। सुषुप्तौ ग्रहणमपि नास्ति, अन्यथा ग्रहणमपि नास्ति। अतः उच्यते न हि सुषुप्ते पूर्वयोरिव अन्यथा ग्रहणं। जाग्रत्यपि अन्यथा ग्रहणं वर्तते, स्वप्नेपि अन्यथा ग्रहणं वर्तते। तादृश अन्यथा ग्रहणलक्षणं स्वप्नदर्शनमपि नास्ति, कामो वा नास्ति, किमपि नास्ति, कामो वा कश्चन न विद्यते। तदेतत् सुषुप्तं स्थानमस्येति सुषुप्तस्थानः। सुषुप्तं स्थानं यस्य सः सुषुप्तस्थानः, सः प्राज्ञः इत्युच्यते। प्राज्ञस्य विशेषणमिदं सुषुप्तस्थानः। स्थानद्वयप्रविभक्तं मनस्पन्दितं द्वैतजातम्। अर्थात् जाग्रति वा भवतु स्वप्ने वा भवतु मनस्पन्दनं तु उभयत्र वर्तते। विशेषः कः इत्युक्तौ जाग्रति बहिरिन्द्रिय सहायोपेतं मनः वर्तते, स्वप्ने तावत् बहिरिन्द्रियहितं केवलं मनः वर्तते इत्येतावदेव। उभयत्र मनस्पन्दनं तु वर्तते। तदेव कथयति स्थानद्वयापेक्षया प्रविभक्तं मनस्पन्दितं द्वैतजातं। तत्र स्वप्ने केवलं मनस्पन्दनमात्रेण सर्वं प्रपञ्चं पश्यति। तत्र वस्तुतः प्रपञ्चः अन्यः कोऽपि नास्ति बहिरिन्द्रियविषयत्वेन। तादृश मनस्पन्दितं द्वैतजातं तथा रूप अपरित्यागेन अविवेकापन्नं। तथा रूप द्वैतरूपेण जागृति यादृशं दृष्टं तादृशं रूपं नैव परित्यक्तं, तथैव पश्यति। अतः
अविवेकापन्नं नैशतमोग्रस्तमिव अविवेक परन्तु परस्परं पृथक्कृत्य ज्ञातुं न प्रभवति कुतः निशा निशातमः रात्रिगत अंधकारः अविद्या नैशतमो ग्रस्तम् इव इदानीम् अंधकारे विद्यमानस्य विषयाणां पृथक् पृथक् पार्थक्येन ग्रहणं न भवति एवमेव पृथक् कृत्य ग्रहणं न संभवति नैशतमोग्रस्तमिव अहः सप्रपञ्चम् एकीभूतम् इत्युच्यते सप्रपञ्चम् एकीभूतः सर्वमपि एकीभूतमिव भवति किमपि ज्ञातुं पृथग्रूपेण ज्ञातुं न प्रभवति अत एव स्वप्नजाग्रन्मनस्पन्दनानि प्रज्ञानानि घनीभूतानि वा अतः सुषुप्तिकाले जाग्रतिदृष्टानि अथवा स्वप्नदृष्टानि वा सर्वाण्यपि स्पन्दनानि मनस्पन्दनद्वारा जागृति गृह्णाति स्वप्ने गृह्णाति मनोद्वारा एव ग्रहणं सर्वदा तादृशमनस्पन्दनानि सर्वाण्यपि सुषुप्तौ तत्र प्रज्ञानानि घनीभूतानि वा पृथक् कृत्य ज्ञातुं न प्रभवन्ति इट इज जस्ट लाइक एन आइस वॉल तथा रूपेण मनस्पन्दनं सर्वमपि घनीभूतमिव तिष्ठति किमपि पृथक् कृत्य ज्ञातुं न प्रभवति अत एव सुषुप्तौ किमपि न जानाति सेयम् अवस्था अविवेकरूपत्वात् प्रज्ञानघनः प्रज्ञानमेव घनीभूतरूपेण वर्तते प्रकृष्टः अज्ञः प्राज्ञः इत्युच्यते सुषुप्त्यवस्थायाम् अज्ञानं तावत् अधिकरूपेण अज्ञानस्य आधिक्येनैव किमपि न जानाति अतः अविवेकरूपत्वात् इयम् अवस्था अविवेकरूपेण स्वप्ने सुखमस्वाप्तम् इति कथयति झटिति न किञ्चित् अवेदिषम् इति यथा रात्रौ नैशेन तमसा अभिभज्यमानं सर्वं घनमिव तद्वत् प्रज्ञानघनः अंधकारे प्रविष्टस्य सर्वम् अपि घनीभूत अंधकार इव भाति किमपि न पृथक् जानाति तद्वदत्रापि सुषुप्तौ अत एव प्रज्ञानघनः एव शब्दान्न जात्यन्तरं प्रज्ञानव्यतिरेकेण अस्ति इत्यर्थः एव इति शब्दः अन्ययोगव्यवच्छेदार्थः अर्थात् एतादृश जात्यन्तरं प्रज्ञानव्यतिरिक्तं किमपि तत्र न भवति सुषुप्तौ प्रज्ञानव्यतिरिक्तं किमपि न भवति अतिरिक्तं किमपि न भवति मनसो विषय विषय्याकार स्पन्दन आयास दुःखाभावात् आनन्दमयः इदानीं जागृति मनस्पन्दनानि वर्तन्ते स्वप्ने मनस्पन्दनानि भवन्ति मनसः स्पन्दनेन मनसि आयासः कदाचित् जायते सुषुप्तौ तावत् मनस्पन्दनमेव न भवति इति कृत्वा आयासाभावः दुःखाभावः अत एव दुःखाभावात् आनन्दमयः दुःखाभावे सति आनन्दमयः आनन्दस्यैव स्वरूप न आनन्द एव अनात्यन्तिकत्वं परन्तु अयम् आनन्दमयः इत्युच्यते अत्र स्वारस्यं किं भवति आनन्दः अन्यः आनन्दमयः अन्यः मयट् शब्दः विकारार्थे भवति प्राचुर्यार्थे अपि भवति विकारार्थे अपि भवति इत्युच्यते आनन्दमयाधिकरणे बहुधा तत्र पराक्रान्तम् अत्र आनन्दमयः इत्युच्यते न तु आनन्दः कुतः इत्युक्तौ अविद्यालेशः तत्र वर्तते आनन्द एव भवति चेत् अविद्यालेशस्य अपेक्षा एव न भवति अविद्यालेशः न भवति सा एव मुक्तिः इति स्यात् परन्तु सा मुक्तिर्न अतः आनन्दमयः इति न आनन्द एव अनात्यन्तिकत्वा आत्यन्तिकरूपेण अत्यन्तमेव आनन्दः नास्ति आनन्दः अस्ति आनन्दस्य आधिक्यमस्ति परन्तु अविद्याबीजं सूक्ष्मरूपेण अस्ति अतः आनन्दमयः यथा लोके निरायासस्थितः सुखी आनन्दभुक् उच्यते तत्र लोकेपि अयं व्यवहारः यस्य तावत् आयासादिकं किमपि नास्ति सः सुखी आनन्दमयः इत्येव आनन्दभुक् इत्युच्यते अत्यन्त अनायासरूपा हि यं स्थितिः अनेन अनुभूयते इति आनन्दभुक् आनन्दमेव भुङ्क्ते इति आनन्दभुक् आनन्दं भुङ्क्ते इति आनन्दभुक् आनन्दरूपेण इयं स्थितिः अत्यन्त अनायासरूपा सुषुप्तिं सर्वोऽपि कामयते किमर्थम् अनायासरूपत्वात् आनन्दरूपत्वात् एषोऽस्य परम आनन्दः इति श्रुतिः एषः एव अस्य परमः आनन्दः
व्यावहारिक्यां दशायां तत्र ब्रह्माद्वैतानुभवरहितस्य अत्यन्तम् आनन्दः कदा भवति इत्युक्तौ सुषुप्तावेव। सुषुप्त्यपेक्षया अधिकानन्दभोगः मनुष्यस्य नास्त्येव संसारदशायां। स्वप्नादिप्रतिबोधचेतः इति द्वारीभूतत्वात् चेतोमुखः। चेतोमुखः इति किमर्थं? तत्र सुषुप्त्यवस्थातः पुनः अवस्थान्तरं प्रति गन्तव्यं। स्वप्नावस्थां वा पुनः जागृतावस्थां वा यदि आगच्छति तदर्थं द्वारीभूतत्वात् स्वप्नादिप्रतिबोधचेतः प्रति इयम् अवस्था द्वारीभूतावस्था इति कृत्वा चेतोमुखः इति। बोधलक्षणं वा चेतोद्वारं मुखमस्य स्वप्नाद्यागमनं प्रति इति चेतोमुखः। अथवा बोधलक्षणं, बोधः नाम ज्ञानमेव। ज्ञानं नाम वृत्त्यात्मकं ज्ञानं कदा जायते? स्वप्ने जायते, जागृते जायते। सुषुप्त्यवस्थातः स्वप्नं वा गच्छेत्, जागृत् वा आगच्छेत्, उभयमपि ज्ञानात्मकमेव, ज्ञानरूप अवस्थाद्वयम्। अतः बोधलक्षणं वा चेतोद्वारं मुखम् अस्य स्वप्नाद्यागमनं प्रति इति चेतोमुखः। भूतभविष्यज्ञातृत्वं सर्वविषयज्ञातृत्वम् अस्यैवेति प्राज्ञः। अयं प्राज्ञः कथं भवति? प्रकृष्टतया जानाति इति प्राज्ञः इति वक्तव्यं चेत् ज्ञाने प्रकृष्टत्वं कीदृशम् इति शङ्कायां भूतभविष्यद्वर्तमानज्ञातृत्वात् अयं प्राज्ञः। यदा भूतभविष्यज्ञातृत्वम् अथवा सर्वविषयज्ञातृत्वम् अस्यैव भवति। सर्वविषयं ज्ञातृत्वं कदा ज्ञानी भवति? भूतभविष्यद्वर्तमानकालत्रितयज्ञानवत्वं यस्य भवति सः अपि अयं शुद्धः सुषुप्त्यवस्थापन्नः एव जीवः, सः प्राज्ञः इति। सुषुप्तोऽपि हि भूतपूर्वगत्या प्राज्ञः उच्यते। भूतपूर्वगत्या पूर्वं ज्ञानवान् आसीत्, सुषुप्त्यवस्थायां ज्ञानं नास्ति, तथा प्राज्ञा कथम् इति प्रश्ने पूर्वं ज्ञानवान् आसीत् किल? स्वप्ने ज्ञानवान् आसीत्, जागृति ज्ञानवान् आसीत्, भूतपूर्वगत्या प्राज्ञः उच्यते इति एकः विशेषः। अथवा प्रज्ञप्तिमात्रम् अस्यैव असाधारणं रूपमिति प्राज्ञः। अथवा सुषुप्त्यवस्थायां जीवः केन रूपेण तिष्ठति इत्युक्तौ केवलं प्राज्ञरूपेण तदेव कथयति। प्रज्ञप्तिमात्रं, प्रज्ञप्तिः प्रज्ञानं, प्रज्ञानम् अर्थात् ज्ञानस्वरूपेण एव तिष्ठति। ज्ञानस्वरूपं यद्यपि अविद्यया आवृतं भवति, अथापि ज्ञानस्वरूपमात्रं, तदतिरिक्तं तत्र तस्य किमपि शरीरादिकं किमपि न भवति। तस्मात् प्राज्ञः। इतरयोः विशिष्टमपि विज्ञानम् अस्ति। इतरापेक्षया अस्य इतर अवस्थाद्वयापेक्षया अत्र विद्यमानं विज्ञानमेव भिन्नं। सोऽयं प्राज्ञस्तृतीयः पादः। एष सर्वेश्वर एषोऽन्तर्याम् एष योनिः सर्वस्य प्रभवाप्ययौ हि भूतानाम्। एष हि स्वरूपावस्थः सर्वेश्वरः अयमेव। स्वरूपावस्था, स्वरूपेण यदा तिष्ठति स एव सर्वेश्वरः। स्वाधिदैविकस्य भेदजातस्य सर्वस्य ईशिता। सर्वस्यापि प्रपञ्चस्य आधिदैविकस्य भेदजातस्य, आधिदैविकं भेदजातं सर्वमपि अस्य वशे वर्तते इति सर्वस्य ईशिता। नैतस्माज्जातन्तरभूतः अन्येषामिव, अन्येषामिव अस्य जात्यन्तरभूतः अन्यः कश्चन न भवति। प्राणबन्धनं हि सौम्यमनः इति श्रुतेः। कुतः इत्युक्तौ अयं तावत् प्राणबन्धनं हि सौम्यमनः इत्येवं तस्य रूपम् अन्येषामिव। अयमेव हि सर्वस्य सर्वभेदावस्थः ज्ञाता इत्येष सर्वज्ञः। अयमेव सर्वज्ञः अर्थात् सुषुप्त्यवस्थायाम् इतर अवस्थाद्वयापेक्षया कश्चन विशेषः वर्तते। सः कारणोपाधिः भवति। कारणोपाधिरीश्वरः। कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति अन्यत्र उच्यते। कारणं तावत् तत्र अज्ञानमेव, अज्ञानमेव आश्रित्य वर्तते इति कृत्वा तस्य
उपाधिसम्बन्धः अस्ति इति कृत्वा उपाधिसम्बन्धात् तस्य जीवत्वं प्राज्ञोऽपि जीवः एव। अतः तस्य अयमेव हि सर्वस्य सर्वभेदावस्थः ज्ञाता। सर्वभेद अवस्थायां विद्यमानः सः ज्ञाता, सर्वमपि जानाति इति कृत्वा एषः सर्वज्ञः। सर्वस्य ज्ञाता इति सर्वज्ञः। एषः अन्तर्यामी, अनन्तरम् अनुप्रविश्य सर्वेषां भूतानां नियन्तापि एष एव। अनेन किमुक्तं? योऽयं प्राज्ञरूपेण सुषुप्त्यवस्थापन्नः जीवः भवति स एव अन्तर्यामिरूपेण अनुप्रविश्य विद्यमानः सर्वेषां भूतानां नियन्ता इति कथने वस्तुतः सर्वभूतनियन्तृत्वं कस्य धर्मः? परमात्मनो धर्मः। अयं तत्र प्राज्ञः एव अन्तर्यामी सर्वस्यापि नियन्ता इति कथनेन प्राज्ञः एव परमात्मा इति जीवब्रह्मैक्यमेव तत्र उच्यते। वस्तुतः भाविगत्या उत्तरत्र ज्ञानोत्तरम् अयमेव तत्र परमात्मा भवति इति कृत्वा नियन्तापि एष एव। अत एव यथोक्तं सभेदं जगत् प्रसूयते इत्येष योनिः सर्वस्य। अयमेव सर्वस्यापि योनिः कारणं। कुतः? सभेदं जगत्, भेदसहितं जगत् अनेनैव प्रसूयते। अतः योनिः सर्वस्यापि कारणं। यतः एवं प्रभवश्च अप्ययश्च, प्रभवाप्ययौ हि भूतानाम् एष एव। अयमेव जीवः सर्वस्यापि भूत सुषुप्त्यवस्थायां सर्वस्यापि अप्ययः, अप्ययो नाम लयः भवति। तदनन्तरं सर्वस्यापि उत्पत्तिः भवति। तदपि अस्मादेव कारणात्। अस्मादेव कारणात् अस्मिन्नेव सर्वं लीयते, अस्मादेव कारणात् सर्वमपि जायते। सर्वस्यापि प्रभवः, सर्वस्यापि अप्ययः इति प्रभवाप्ययौ अपि अस्मादेव भूतानाम् एष एव। एतादृश प्रभवस्यापि अप्ययस्यापि अयमेव कारणीभूतः इति। अतः परं हृदयभूतं मंत्रं विवृण्वन्ति भाष्यकाराः। नान्तः प्रज्ञं न बहिष्प्रज्ञं नोभयतः प्रज्ञं न प्रज्ञानघनं न प्रज्ञं नाप्रज्ञम् अदृष्टमव्यवहार्यमग्राह्यमलक्षणमचिन्त्यम् अव्यपदेश्यम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतं चतुर्थं मन्यन्ते स आत्मा सविज्ञेयः।